श्रीगणेशहृदयम्। शिव उवाच गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागा शीघ्रेण शान्तिदं परम्। अस्य श्रीगणेशहृदयस्तोत्रमन्त्रस्य शम्भुर्ऋषिः नानाविधानि छन्दांसि श्रीमत्स्वानन्देषु गणेशो देवता गमिति बीजं ज्ञानात्मिका शक्तिः नादः कीलकम्। श्रीगणपतिप्रीत्यर्थमभीष्टसिद्ध्यर्थं जपे विनियोगः। ध्यानम् सिन्दूराभन्त्रिनेत्रं पृथुतरजठरं रक्तवस्त्रावृतं तं पाशं चैवाङ्कुशं वैरदनमभयदं पाणिभिः सन्दधानम्। सिद्ध्या बुद्ध्या च श्लिष्टं गजवदनमहं चिन्तयेह्येकदन्तं नानाभूषाभिरामन्निजजनसुखदन्नाभिषेशं गणेशम्। ॐ गणेशमेकदन्तं च चिन्तामणिं विनायकं ढुण्ढिराजमयूरेशं लम्बोदरं गजाननम्। हेरम्बं वक्रतुण्डं च ज्येष्ठराजन्निजस्थितम् आशापूरन्तु वदनं विकटं धरणीधरम्। सिद्धिबुद्धिपतिं वन्दे ब्रह्मणस्पतिसंज्ञितम् माङ्गल्येशं सर्वपूज्यं विघ्नानान्नायकं परम्। एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम्। गकाररूपं विविधं चराचरं णकारगं ब्रह्म तथा परात्परम्। तयोस्थितास्तस्य गणाः प्रकीर्तिता गणेशमेकं प्रणमाम्यहं परम्। मायास्वरूपं तु सदैव वाचकं दन्तः परो मायिकरूपधारकः। योगे तयोरेकरदं सुमानिनि धीस्थन्नतोऽहं जनभक्तिलालसम्। चित्तप्रकाशं विविधेषु संस्थं लेपावलेपादिविवर्जितं च भोगैर्विहीनं त्वथ भोगकारकं चिन्तामणिं तं प्रणमामि नित्यम्। विनायकन्नायकवर्जितं प्रिये विशेषतो नायकमीश्वरात्मनाम्। निरङ्कुशं तं प्रणमामि सर्वदं सदात्मकं भावयुतेन चेतसा। वेदाः पुराणानि महेश्वरादिकाः शास्त्राणि योगेश्वरदेवमानवाः। नागासुरा ब्रह्मगणाश्च जन्तवो ढुण्ढन्ति वन्दे त्वथ ढुण्ढिराजकम्। मायार्थवाच्यो मयूरप्रभावो नानाभ्रमार्थं प्रकरोति तेन तस्मान्मयूरेशमथो वदन्ति नमामि मायापतिमासमन्तात्। यस्योदराद्विश्वमिदं प्रसूतं ब्रह्माणि तद्वज्जठरे स्थितानि आनन्त्यरूपं जठरं हि यस्य लम्बोदरं तं प्रणतोऽस्मि नित्यम्। जगद्गलाधो गणनायकस्य गजात्मकं ब्रह्मशिरः परेशं तयोश्च योगे प्रवदन्ति सर्वे गजाननं तं प्रणमामि नित्यम्। दीनार्थवाच्यस्त्वथ हेर्जगच्च ब्रह्मार्थवाच्यो निगमेषु रम्भः
तत्पालकत्वाच्च तयोः प्रयोगे हेरम्बमेकं प्रणमामि नित्यम् विश्वात्मकं यस्य शरीरमेकं तस्माच्च वक्त्रं परमात्मरूपम् तुण्डं तदेवं हि तयोः प्रयोगे तं वक्रतुण्डं प्रणमामि नित्यम् माता-पिता यं जगतां परेषां तस्यापि माता जनकादिकन्ना श्रेष्ठं वदन्ति निगमाः परेशं तं ज्येष्ठराजं प्रणमामि नित्यम् नानाचतुस्थं विविधात्मकेन संयोगरूपेण निजस्वरूपम् पूर्यस्य सा पूर्णसमाधिरूपा स्वानन्दनाथं प्रणमामि चातः मनोरथान् पूरयतीह गङ्गे चराचराणां जगतां परेषाम् अतो गणेशं प्रवदन्ति चाशा प्रपूरकन्तं प्रणमामि नित्यम् वरैः समास्थापितमेव सर्वं विश्वं तथा ब्रह्मविहारिणा च अतः परं विप्रमुखा वदन्ति वरप्रदन्तं वरदन्नतोऽस्मि मायामयं सर्वमिदं विभाति मिथ्यास्वरूपं भ्रमदायकं च तस्मात् परं ब्रह्म वदन्ति सत्यमेनं परेशं विकटं नमामि चित्तस्य प्रोक्ता मुनिभिः पृथिव्यो नानाविधा योगिभिरेव गङ्गे तासां सदाधारक एष वन्दे चाहं हि धरणीधरमादिभूतम् विश्वात्मिका ब्रह्ममयी हि बुद्धिः तस्या विमोहप्रदिका च सिद्धिः ताभ्यां सदा खेलति योगनाथः तं सिद्धिबुद्धिशमथो नमामि असत्यसत्याम्यतुरीयनैज गनिवृत्तिब्रह्माणि विरच्य खेलकः सदा स्वयं योगमयेन भाति तमानतोऽहं त्वथ ब्रह्मणस्पतिम् अमङ्गलं विश्वमिदं सहात्मभिः अयोगसंयोगयुतं प्रणश्वरं ततः परं मङ्गलरूपधारकं नमामि माङ्गल्यपतिं सुशान्तिदम् सर्वत्र मान्यं सकलावभासकं सुज्ञैः शुभादावशुभादिपूजितं पूज्यन्न तस्मान्निगमादिसम्मतं तं सर्वपूज्यं प्रणतोऽस्मि नित्यम् भुक्तिं च मुक्तिं च ददाति तुष्टो यो विघ्नः भक्तिप्रियो निजेभ्यः भक्त्या विहीनाय ददाति विघ्नान् तं विघ्नराजं प्रणमामि नित्यम् नामार्थयुक्तं कथितं प्रीयेते विघ्नेश्वरस्यैव परं रहस्यम् सप्तत्रिनाम्नां हृदयं नरो यो ज्ञात्वा परं ब्रह्ममयो भवेदिह यत् श्रीमद्गलपुराणे गणेशहृदयस्तोत्रम्।